श्रीबटुकभैरवस्तोत्रम्। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् श्मशानवासी मांसाशी खर्पराशि स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कङ्कालः कालः शमनः कलाकाष्ठातनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रो ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत् त्रिवृत्ततनयो डिम्भः शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखी सखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जृम्भणो मोहनस्तम्भी मारणः क्षोभणस्तथा शुद्धनीलाञ्जनप्रख्य देहः मुण्डविभूषणः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधिः कान्तः कामिनी वशकृद्विषी जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधिमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् श्मशानवासी मांसाशी खर्पराशि स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कङ्कालः कालः शमनः कलाकाष्ठातनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च। कमनीयः कलानिधिः। त्रिनेत्रो ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत्। त्रिवृत्ततनयो डिम्भः शान्तः शान्तजनप्रिय। बटुको बटुवेशश्च खट्वाङ्गवरधारकः। भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः। धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः। प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः। अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधारः षडाधारः सर्पयुक्तः शिखी सखः। भूधरो भूधराधीशो भूपतिर्भूधरात्मजः। कपालधारी मुण्डी च नागयज्ञोपवीतवान्। जृम्भणो मोहनस्तम्भी मारणः क्षोभणस्तथा। शुद्धनीलाञ्जनप्रख्य देहः मुण्डविभूषणः। बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः। सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः। कामी कलानिधिः कान्तः कामिनी वशकृद्विषी। जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधिमयः। सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः। क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट्। श्मशानवासी मांसाशी खर्पराशि स्मरान्तकृत्। रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः। कङ्कालः कालः शमनः कलाकाष्ठातनुः कविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः। अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः। धनदो धनहारी च धनवान् प्रतिभागवान्। नागहारो नागकेशो व्योमकेशः कपालभृत्। कालः कपालमाली च कमनीयः कलानिधिः। त्रिनेत्रो ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत्। त्रिवृत्ततनयो डिम्भः शान्तः शान्तजनप्रिय। बटुको बटुवेशश्च खट्वाङ्गवरधारकः। भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः। धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः। प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः। अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधारः षडाधारः सर्पयुक्तः शिखी सखः। भूधरो भूधराधीशो भूपतिर्भूधरात्मजः। कपालधारी मुण्डी च नागयज्ञोपवीतवान्। जृम्भणो मोहनस्तम्भी मारणक्षोभणस्तथा। शुद्धनीलाञ्जनप्रख्य देहः मुण्डविभूषणः। बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः। सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः। कामी कलानिधिः कान्तः कामिनी वशकृद्विषी। जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधिमयः। सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः। क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट्। श्मशानवासी मांसाशी खर्पराशि स्मरान्तकृत्। रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः। कङ्कालः कालः शमनः कलाकाष्ठातनुः कविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः। अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः। धनदो धनहारी च धनवान् प्रतिभागवान्। नागहारो नागकेशो व्योमकेशः कपालभृत्। कालः कपालमाली च कमनीयः कलानिधिः। त्रिनेत्रो ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत्। त्रिवृत्ततनयो डिम्भः शान्तः शान्तजनप्रिय। बटुको बटुवेशश्च खट्वाङ्गवरधारकः। भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः। धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः। प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः। अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधारः षडाधारः सर्पयुक्तः शिखी सखः। भूधरो भूधराधीशो भूपतिर्भूधरात्मजः। कपालधारी मुण्डी च नागयज्ञोपवीतवान्। जृम्भणो मोहनस्तम्भी मारणः क्षोभणस्तथा। शुद्धनीलाञ्जनप्रख्य देहः मुण्डविभूषणः। बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः। सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः। कामी कलानिधिः कान्तः कामिनी वशकृद्विषी। जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधिमयः। सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः। क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट्। श्मशानवासी मांसाशी खर्पराशि स्मरान्तकृत्। रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः। कङ्कालः कालः शमनः कलाकाष्ठातनुः कविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः। अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः। धनदो धनहारी च धनवान् प्रतिभागवान्। नागहारो नागकेशो व्योमकेशः कपालभृत्। कालः कपालमाली च कमनीयः कलानिधिः। त्रिनेत्रो ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत्। त्रिवृत्ततनयो डिम्भः शान्तः शान्तजनप्रिय। बटुको बटुवेशश्च खट्वाङ्गवरधारकः। भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः। धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः। प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः। अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधारः षडाधारः सर्पयुक्तः शिखी सखः। भूधरो भूधराधीशो भूपतिर्भूधरात्मजः। कपालधारी मुण्डी च नागयज्ञोपवीतवान्। जृम्भणो मोहनस्तम्भी मारणः क्षोभणस्तथा। शुद्धनीलाञ्जनप्रख्य देहः मुण्डविभूषणः। बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः। सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः। कामी कलानिधिः कान्तः कामिनी वशकृद्विषी। जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधिमयः। सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः। क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट्। श्मशानवासी मांसाशी खर्पराशि स्मरान्तकृत्। रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः। कङ्कालः कालः शमनः कलाकाष्ठातनुः कविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः। अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः। धनदो धनहारी च धनवान् प्रतिभागवान्। नागहारो नागकेशो व्योमकेशः कपालभृत्। कालः कपालमाली च कमनीयः कलानिधिः। त्रिनेत्रो ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत्। त्रिवृत्ततनयो डिम्भः शान्तः शान्तजनप्रिय। बटुको बटुवेशश्च खट्वाङ्गवरधारकः। भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः। धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः। प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः। अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधारः षडाधारः सर्पयुक्तः शिखी सखः। भूधरो भूधराधीशो भूपतिर्भूधरात्मजः। कपालधारी मुण्डी च नागयज्ञोपवीतवान्। जृम्भणो मोहनस्तम्भी मारणः क्षोभणस्तथा। शुद्धनीलाञ्जनप्रख्य देहः मुण्डविभूषणः। बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः। सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः। कामी कलानिधिः कान्तः कामिनी वशकृद्विषी। जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधिमयः। सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः। क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट्। श्मशानवासी मांसाशी खर्पराशि स्मरान्तकृत्। रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः। कङ्कालः कालः शमनः कलाकाष्ठातनुः कविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः। अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः। धनदो धनहारी च धनवान् प्रतिभागवान्। नागहारो नागकेशो व्योमकेशः कपालभृत्। कालः कपालमाली च कमनीयः कलानिधिः। त्रिनेत्रो ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत्। त्रिवृत्ततनयो डिम्भः शान्तः शान्तजनप्रिय। बटुको बटुवेशश्च खट्वाङ्गवरधारकः। भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः। धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः। प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः। अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधारः षडाधारः सर्पयुक्तः शिखी सखः। भूधरो भूधराधीशो भूपतिर्भूधरात्मजः। कपालधारी मुण्डी च नागयज्ञोपवीतवान्। जृम्भणो मोहनस्तम्भी मारणः क्षोभणस्तथा। शुद्धनीलाञ्जनप्रख्य देहः मुण्डविभूषणः। बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः। सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः। कामी कलानिधिः कान्तः कामिनी वशकृद्विषी। जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधिमयः। सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट्। श्मशानवासी मांसाशी खर्पराशि स्मरान्तकृत्। रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः। कङ्कालः कालः शमनः कलाकाष्ठातनुः कविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः। अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः। धनदो धनहारी च धनवान् प्रतिभागवान्। नागहारो नागकेशो व्योमकेशः कपालभृत्। कालः कपालमाली च कमनीयः कलानिधिः। त्रिनेत्रो ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत्। त्रिवृत्ततनयो डिम्भः शान्तः शान्तजनप्रिय। बटुको बटुवेशश्च खट्वाङ्गवरधारकः। भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः। धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः। प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः। अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधारः षडाधारः सर्पयुक्तः शिखी सखः। भूधरो भूधराधीशो भूपतिर्भूधरात्मजः। कपालधारी मुण्डी च नागयज्ञोपवीतवान्। जृम्भणो मोहनस्तम्भी मारणः क्षोभणस्तथा। शुद्धनीलाञ्जनप्रख्य देहः मुण्डविभूषणः। बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः। सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः। कामी कलानिधिः कान्तः कामिनी वशकृद्विषी। जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधिमयः। सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट्। श्मशानवासी मांसाशी खर्पराशि स्मरान्तकृत्। रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः। कङ्कालः कालः शमनः कलाकाष्ठातनुः कविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः। अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः। धनदो धनहारी च धनवान् प्रतिभागवान्। नागहारो नागकेशो व्योमकेशः कपालभृत्। कालः कपालमाली च कमनीयः कलानिधिः। त्रिनेत्रो ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत्। त्रिवृत्ततनयो डिम्भः शान्तः शान्तजनप्रिय। बटुको बटुवेषश्च खट्वाङ्गवरधारकः। भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः। धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः। प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः। अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधारः षडाधारः सर्पयुक्तः शिखी सखः। भूधरो भूधराधीशो भूपतिर्भूधरात्मजः। कपालधारी मुण्डी च नागयज्ञोपवीतवान्। जृम्भणो मोहनस्तम्भी मारणः क्षोभणस्तथा। शुद्धनीलाञ्जनप्रख्य देहः मुण्डविभूषणः। बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः। सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः। कामी कलानिधिः कान्तः कामिनी वशकृद्विषी। जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधिमयः। सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः। क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट्। श्मशानवासी मांसाशी खर्पराशि स्मरान्तकृत्। रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः। कङ्कालः कालः शमनः कलाकाष्ठातनुः कविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः। अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः। धनदो धनहारी च धनवान् प्रतिभागवान्। नागहारो नागकेशो व्योमकेशः कपालभृत्। कालः कपालमाली च कमनीयः कलानिधिः। त्रिनेत्रो ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत्। त्रिवृत्ततनयो डिम्भः शान्तः शान्तजनप्रिय। बटुको बटुवेषश्च खट्वाङ्गवरधारकः। भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः। धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः। प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः। अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधारः षडाधारः सर्पयुक्तः शिखी सखः। भूधरो भूधराधीशो भूपतिर्भूधरात्मजः। कपालधारी मुण्डी च नागयज्ञोपवीतवान्। जृम्भणो मोहनः स्तम्भी मारणः क्षोभणस्तथा। शुद्धनीलाञ्जनप्रख्य देहः मुण्डविभूषणः। बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः। सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः। कामी कलानिधिः कान्तः कामिनी वशकृद्विषी। जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधिमयः। सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः। क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट्। श्मशानवासी मांसाशी खर्पराशि स्मरान्तकृत्। रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः। कङ्कालः कालः शमनः कलाकाष्ठातनुः कविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः। अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः। धनदो धनहारी च धनवान् प्रतिभागवान्। नागहारो नागकेशो व्योमकेशः कपालभृत्। कालः कपालमाली च कमनीयः कलानिधिः। त्रिनेत्रो ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत्। त्रिवृत्ततनयो डिम्भः शान्तः शान्तजनप्रिय। बटुको बटुवेशश्च खट्वाङ्गवरधारकः। भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः। धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः। प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः। अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधारः षडाधारः सर्पयुक्तः शिखी सखः। भूधरो भूधराधीशो भूपतिर्भूधरात्मजः। कपालधारी मुण्डी च नागयज्ञोपवीतवान्। जृम्भणो मोहनः स्तम्भी मारणः क्षोभणस्तथा। शुद्धनीलाञ्जनप्रख्य देहः मुण्डविभूषणः। बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः। सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः। कामी कलानिधिः कान्तः कामिनी वशकृद्विषी। जगद्रक्षाकरोऽनन्तो मायामन्त्रौषधिमयः। सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि। इति श्रीबटुकभैरवस्तोत्रं सम्पूर्णम्।